शतं वर्षः सहस्राणि लिङ्गरूपणे श्रीस्तम्भाय नमः दर्पणं दर्शयामि हरः ॐ मरुतां च विहायतां कामः प्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनम् पुत्रानापो देवीरिहाहित लिङ्गरूपणे श्रीस्तम्भाय नमः छत्रं समर्पयामि हरः ॐ सोमो वा एतस्य राज्यमादत्ते यो राज्यासम्राज्यो वा सोमेन यजते देवसुवामेतानि हवेघं ते भवन्ति एतावन्तो वै देवानाहं सवाः त एवास्मां सवां प्रयश्चन्ति त येन पुनः सुवन्ति राज्याय देवसूराज्या भवति लिङ्गरूपणे श्रीस्तम्भाय नमः चामरध्वजेन समर्पयामि वायुस्ताहं प्रमुक्तु देवः प्रजाप्रतिप्रजया संनिधानः प्रमुञ्चमानो घातं दत्तयजमानाय देवाः लिङ्गरूपणे श्रीस्तम्भाय नमः विजनेन विजयामि बहुक्वै बह्वस्वायै बह्वजाविकायै पूर्वीहियवायै बहुमाशितिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदाशपूरुषायै ह्रयमत्यै पुष्टिमत्यै बहुरायस्पोषायै राजास्तु साम्राज्यं भौज्यं स्वराज्यं वैराग्यम् आरमेष्टं राज्यं महाराज्यमाधिपत्यम् उत्तरनीराजनं कृत्वा ॐ कर्पूरकुवरं करुणावतारं संसारभाषं मृगवेन्द्रहारं सभावसन्तं हृदयारविन्दं भवं भवामि।